गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सिद्धान्तबिन्दुः आदौ दशश्लोकी ग्रन्थस्य प्रथमं श्लोकं पठामः। न भूमिर्न तोयन्न तेजो न वायुः न खन्नेन्द्रियं वा न तेषां समूहः अनैकान्तिकत्वात् सुषुप्त्येकसिद्धः तदेको वशिष्ठः शिवः केवलोऽहम्। इदानीम् अस्माभिः अध्यासव्यवधानतारतम्याच्च प्रेमतारतम्यम् इत्यादि विचारणीयम्। किन्तु तस्मात् पूर्वं गते पाठे यदस्माभिर्विचारितं तदधिकृत्य किञ्चित् विवक्ष्यते। तत्र पूर्वस्मिन् पाठे आदौ यदस्माभिर्दृष्टं न च आत्माश्रयादिदोषप्रसङ्गः अनादित्वेन तन्निरासात् अनादित्वेन उत्पत्त्यभावात् स्वप्रकाशात्मन एव तज्ज्ञप्तिरूपत्वात् इत्येतदस्माभिर्विचारितं। न्यायरत्नावली व्याख्यामधिकृत्य तद्विषये मया किञ्चिदुक्तं च, किन्तु तत्र इतोपि स्पष्टता अपेक्षिता इति मम भाति। तस्मात् स्पष्टतायै भूयोपि किञ्चित् वक्तुमाकाङ्क्षे। तत्र अज्ञानविषये पूर्वपक्षी आत्माश्रयादिदोषं शङ्कते। तदा अस्माभिः पूर्वपक्षी प्रष्टव्यः। अज्ञानविषये ये आत्माश्रयादिदोषाः त्वया उच्यन्ते ते किम् उत्पत्तौ वा ज्ञप्तौ वा इति। अज्ञानस्य उत्पत्तौ वा आत्माश्रयादिदोषाः अज्ञानस्य ज्ञप्तौ वा आत्माश्रयादिदोषाः इति पूर्वपक्षी प्रष्टव्यः। यदि पूर्वपक्षी
अज्ञानस्य उत्पत्तौ दोषाः इत्युच्यते तर्हि तस्य समाधानम् अज्ञानस्य अनादित्वात् तस्य उत्पत्तिरेव नास्ति। उत्पत्तौ सत्यामेव आत्माश्रयादिदोषाः आशंकितुं शक्यन्ते, किन्तु यदि अज्ञानस्य उत्पत्तिरेव नास्ति तर्हि उत्पत्तौ आत्माश्रयादिदोषाः न सम्भवन्ति इति प्रथमस्य पक्षस्य समाधानम्। उत्पत्तौ अज्ञानस्य उत्पत्तौ आत्माश्रयादिदोषाः न सम्भावयितुं शक्यन्ते इति। तर्हि पूर्वपक्षी वदेत् ज्ञप्तौ आत्माश्रयादिदोषाः भवन्ति इति। अज्ञानस्य उत्पत्तौ आत्माश्रयादिदोषाः न सन्ति, किन्तु अज्ञानस्य ज्ञप्तौ नाम ज्ञाने आत्माश्रयादिदोषाः भवेयुः इति पूर्वपक्षिणः चोद्यम् आक्षेपः। तदा पूर्वपक्षी पुनः प्रष्टव्यः, अज्ञानस्य ज्ञप्तौ ये आत्माश्रयादिदोषाः उच्यन्ते ते दोषाः ज्ञप्तेः ज्ञप्तिविषये उच्यन्ते वा ज्ञप्तेः उत्पत्तिविषये उच्यन्ते वा इति। पुनरपि विकल्प्य चोदनीयः। पूर्वम् अज्ञानस्य उत्पत्तिविषये वा ज्ञप्तिविषये वा इति पृष्टः। इदानीं ज्ञप्तेः उत्पत्तिविषये वा ज्ञप्तेः ज्ञप्तिविषये वा एते दोषाः चोद्यन्ते, एते दोषाः आशंक्यन्ते इति पुनरपि पूर्वपक्षी विकल्प्य प्रष्टव्यः। यदि पूर्वपक्षी वदति अज्ञानस्य ज्ञप्तेः उत्पत्तौ, ज्ञप्तिर्नाम ज्ञानम्, अज्ञानस्य ज्ञानस्य उत्पत्तौ आत्माश्रयादिदोषाः शंक्यन्ते इति यदि पूर्वपक्षी ब्रूयात् तर्हि तत्र किमुत्तरम्? अज्ञानस्य या ज्ञप्तिः सा ज्ञप्तिः नित्या, तस्याः ज्ञप्तेः साक्षिरूपत्वात् सा ज्ञप्तिरपि नित्या भवति। नित्यः साक्षी एव अज्ञानस्य ज्ञानम् इत्युच्यते। नाम नित्येन साक्षिणा एव अज्ञानं ज्ञायते इत्यर्थः। तदर्थम् अज्ञानस्य ज्ञानार्थं किञ्चित् वृत्तिज्ञानं नापेक्षितं, प्रमाणजन्यं किमपि ज्ञानं नापेक्षितं, नित्यभूतेन साक्षिणा एव अज्ञानं ज्ञायते इत्यतः अज्ञानस्य ज्ञप्तेः उत्पत्तिविषये आत्माश्रयादिदोषाः न सम्भवन्ति इति प्रथमः पक्षः समाहितः।
ततः परं यदि पूर्वपक्षी वदति अज्ञानस्य ज्ञप्तेः ज्ञप्तौ आत्माश्रयादिदोषा भवेयुः इति पूर्वपक्षी ब्रूयात्, तदा वयं वदामः अज्ञानस्य ज्ञप्त्यर्थम् अन्यत् किमपि नापेक्षितम्। यदि अज्ञानस्य ज्ञप्तिः ज्ञप्त्यन्तरम् अपेक्षते तदैव तत्र आत्माश्रयादिदोषाः सम्भावयितुं शक्यन्ते। किन्तु अज्ञानस्य या ज्ञप्तिः सा स्वयं प्रकाशा भवति, तस्याः साक्षित्वात् साक्षिणः स्वयं प्रकाशत्वात् अज्ञानस्य ज्ञप्तिः ज्ञप्त्यन्तरं नापेक्षते इत्यतः अज्ञानस्य ज्ञप्तेः ज्ञप्तौ अपि आत्माश्रयादिदोषाः न सम्भवन्ति इति आत्माश्रयादिदोषप्रसङ्गः समाहितो भवति। एवं न्यायरत्नावली व्याख्यानरीत्या मया इयं पङ्क्तिर्व्याख्यायि। इतः परं अग्रे पश्यामः। तत्र आत्मानात्मनोः इतरेतराध्यासः तत्रापि अनात्मनां परम्परया क्रमेण आत्मनि अध्यासो भवति इत्येतदस्माभिर्दृष्टम्। आदौ अज्ञानस्य अध्यासः, ततः परम् अज्ञानविशिष्टे आत्मनि अहङ्कारस्य अध्यासः, ततः परम् इन्द्रियाणाम् अध्यासः। एवं रीत्या अस्माभिः आत्मानात्मनोः इतरेतराध्यासस्य क्रमो दृष्टः। तस्मात् सर्वेषाम् अनात्मनाम् आत्मनि युगपदध्यासो न भवति। प्रथमतः अज्ञानस्य अध्यासः, ततः परम् अहङ्कारस्य अध्यासः इत्येवं रीत्या क्रमेणैव अनात्मनाम् अध्यासः आत्मनि भवति इत्यतः तत्र अध्यासस्य व्यवधानतारतम्यं दृश्यते। अध्यासस्य व्यवधानं दृश्यते। व्यवधानं नाम यदि प्रथमतः अज्ञानम् अध्यस्यते आत्मनि, ततः परम् अन्तःकरणमध्यस्थम् इति चेत् तत्र अन्तःकरणस्य अध्यासे व्यवधानं वर्तते। नाम अन्तःकरणम् आत्मनि साक्षान्नाध्यस्यते। अन्तःकरणाध्यासः
अज्ञानाध्यासेन व्यवहितो भवति। ततः परम् इन्द्रियाणाम् अध्यासो भवति इत्यतः इन्द्रियाणाम् अध्यासः अज्ञान अंतःकरणाध्यासाभ्यां व्यवहितो भवति। एवं अध्यासस्य व्यवधाने तारतम्यं दृश्यते। कस्यचिद् अध्यासस्य व्यवधानं न्यूनं भवति, यथा अंतःकरणाध्यासस्य व्यवधानं न्यूनं। केवलेन अज्ञानस्य अध्यासेन अंतःकरणाध्यासो व्यवहितः इत्यतः अंतःकरणाध्यासः तस्य व्यवधानम् अल्पं वर्तते। किन्तु देहस्य अध्यासः, स्थूलशरीरस्य अध्यासः इतोपि व्यवहितो भवति। तत्र इन्द्रियाध्यासः, तदनन्तरम् इन्द्रियाध्यासात् ऊर्ध्वमेव स्थूलशरीरस्य अध्यासो भवति। तस्मात् तद्व्यवहितं भवति। एवम् अध्यासानां व्यवधानतारतम्यं दृश्यते। तारतम्यं नाम न्यूनाधिक्यं दृश्यते। अध्यासव्यवधानतारतम्यात् तत्र प्रेमतारतम्यम् अपि दृश्यते। तदेवात्र अभिहितम् अध्यासव्यवधानतारतम्याच्च प्रेमतारतम्यम् इति। नाम यत्र अध्यासस्य व्यवधानम् अल्पं तत्र प्रेमस्य आधिक्यं भवेत्। अध्यासस्य व्यवधानम् अल्पं चेत् तत्र प्रेम्णः आधिक्यम्। अधिकः प्रेमा दृश्यते। यत्र अध्यासस्य व्यवधानम् अधिकं भवति, प्रथमतः अध्यासस्य व्यवधानं न्यूनं चेत् प्रेम्णः आधिक्यम्। अध्यासस्य व्यवधाने आधिक्यं वर्तते चेत् तत्र प्रेम्णः न्यूनता स्यात्। यत्र व्यवधानम् अधिकं तत्र प्रेम न्यूनं। यत्र व्यवधानं न्यूनं तत्र प्रेमा अधिकः। एवं व्यवधानतारतम्यात् प्रेमतारतम्यं दृश्यते। अस्मिन् किं प्रमाणम् इति चेत् अस्माकम् अनुभवः एव अत्र प्रमाणं भवति। कस्मिन् अस्माकं प्रेमाधिक्यं दृश्यते इति पृष्टे सति यत्र अध्यासं व्यवधानं न्यूनं वर्तते, यथा अस्माकम् अंतःकरणं प्रति, अंतःकरणं वा अहंकारो वा, अहंकारं प्रति अस्माकं प्रेमा अधिको भवति, प्रेमाधिक्यं दृश्यते। वयं सर्वं त्यक्तुं पारयामः, किन्तु अहंकारं न त्यजामः।
इत्युक्ते तत्र प्रेम्णः आधिक्यं वर्तते इत्यर्थः। ततः परम् इन्द्रियाणि इन्द्रियविषये देहापेक्षया अपि प्रेम अधिको भवति। यदि देहस्य काचित् हानिर्भवति चेत् भवतु नाम, किन्तु इन्द्रियं वयं रक्षितुम् इच्छामः। एतेन किं ज्ञायते? इन्द्रियं प्रति देहापेक्षया अधिकं प्रेम भवति। एतत् वार्तिककारैरुक्तं, तदुक्तं वार्तिकामृते। एतद्वार्तिकामृते नाम बृहदारण्यकवार्तिकनामके ग्रन्थे सुरेश्वराचार्यैः एतद् उक्तम्। वित्तात् पुत्रः प्रियः पुत्रात्, पिण्डः पिण्डात् तथेन्द्रियम्, इन्द्रियेभ्यः प्रियः प्राणः, प्राणादात्मा परः प्रियः इति। एवं प्रेमतारतम्यं वार्तिककारैरभिहितम्। वित्तात् पुत्रः प्रियः, कस्यचित् पुत्रः वर्तते, वित्तम् अपि वर्तते। पुत्रवित्तयोर्मध्ये कस्मिन् प्रेमाधिक्यं दृश्यते? पुत्रे प्रायः प्रेमाधिक्यं दृश्यते। वित्तात् पुत्रः प्रियः। पुत्रात् पिण्डः प्रियः। पुत्रात् प्रियः कः? पिण्डः। पिण्डः नाम इदं स्थूलशरीरं। स्थूलशरीरं पुत्रादपि प्रियो भवति। यदि कस्मिंश्चित् गृहे दाहो भवति, नाम गृहं प्रज्वलितं भवति, प्रदीप्तं भवति, अग्निना दग्धं भवति, तदा दह्यमाने गृहे अहमपि अस्मि, मम पुत्रोऽप्यस्ति इति चेत् आदौ कं रक्षितुमिच्छामि? कदाचित् पुत्रं विहायापि आत्मानं रक्षितुमिच्छन्ति जनाः। एवं दृश्यते। तस्मात् पुत्रात् पिण्डः प्रियः। पिण्डात् तथेन्द्रियं, पिण्डादपि प्रियः नाम स्थूलशरीरादपि प्रियः। प्रियं किम् इत्युक्ते इन्द्रियं प्रियं भवति। स्थूलशरीरापेक्षया इन्द्रियाणि प्रियाणि भवन्ति। इन्द्रियेभ्यः प्रियः प्राणः। इन्द्रियेभ्यः अपि प्राणः प्रियो भवति। अत्र प्राणो नाम अन्तःकरणम् इत्यर्थः। अन्तःकरणमेव प्राणशब्देनाभिहितं वर्तते, न तु पञ्चप्राणाः। प्राणादात्मा परः प्रियः। प्राणादपि प्रियः परः आत्मा, परमात्मा, आत्मा इति। पिण्डः स्थूलशरीरं। ग्रन्थकारः स्वयमेव
केषाञ्चित् पदानाम् अर्थं ज्ञापयति। पिण्डः नाम स्थूलशरीरं। पिण्डः इत्युक्ते तत्र अन्नग्रासः पिण्डशब्देनाभिधीयते। यथा श्राद्धावसरे पिण्डदानं नाम किम्? अन्नग्रासस्य पिण्डम् इति नाम वर्तते। किन्तु अत्रापि स एवार्थः न स्वीकार्यः इत्यतः आचार्यः स्वयमेव पिण्डशब्दस्यार्थं वदति। पिण्डः स्थूलशरीरम् इति। प्राणः अन्तःकरणम्। अत्र प्राणशब्देन अन्तःकरणं विवक्षितम्। देहापेक्षया च इन्द्रियाणां प्रियत्वं शस्त्रवृष्ट्यादिधारापाते चक्षुरादीनां मीलनदर्शनात् अनुभवसिद्धम्। देहापेक्षया इन्द्रियाणां प्रियत्वं। देहापेक्षया इन्द्रियाणि प्रियाणि इत्यत्र किं प्रमाणम् इति चेत् कदाचित् शस्त्रपातो भवति। कश्चित् केनचित् शस्त्रेण अस्मान् हन्तुं प्रयतते। तदा वयं किं कुर्मः? चक्षुर्निमीलनं कुर्मः। चक्षुर्निमीलनं कुतः क्रियते? देहे काचित् हानिर्भवति चेत् भवतु, किन्तु चक्षुषी रक्षणीये इति कृत्वा चक्षुर्निमीलनम् अस्माभिः क्रियते। शस्त्रपाते अथवा वृष्ट्यादिधारापाते कश्चित् यथा होलिकासमये, होलिकापर्वसमये किं भवति? जनाः वर्णप्रक्षेपं कुर्वन्ति। यदा जनाः वर्णप्रक्षेपं कुर्वन्ति तदा वयं किं कुर्मः? चक्षुर्निमीलनं कुर्मः। शरीरे पतति चेत् पततु, किन्तु चक्षुषी रक्षितव्ये। शस्त्रवृष्ट्यादिधारापाते चक्षुरादीनां मीलनदर्शनात् अनुभवसिद्धं। देहापेक्षया इन्द्रियाणां प्रियत्वम् अस्माकम् अनुभवसिद्धम्। तेन अन्योन्याध्यासात् चिदचिद्ग्रन्थिरूपः अध्यासः। एवं प्रेम्णि यः तारतम्यो दृश्यते, यत् तारतम्यं दृश्यते, इदं तारतम्यम् अपि अध्यासस्य व्यवधानतारतम्ये प्रमाणं भवति। यत्र व्यवधानस्य आधिक्यं तत्र प्रियत्वं न्यूनं भवति। तस्मात् अध्यासं व्यवधाने यः क्रमः प्रदर्शितः तस्य क्रमस्य संभावनार्थम् आचार्यैः प्रेमतारतम्यं प्रदर्शितम्। विषयेषु
देहेन्द्रियादिषु वा बाह्यविषयेषु वा अस्माकं प्रेम्णि तारतम्यं दृश्यते इत्येतत्तु अनुभवसिद्धं। किन्तु एतेन किं ज्ञायते इत्युक्ते अध्यासस्य अपि तारतम्यं वर्तते इत्येतद् ज्ञायते। अध्यासव्यवधानतारतम्यस्य संभावनार्थं प्रेमतारतम्यम् अभिहितम्। तेन अन्योन्याध्यासात् चिदचिद्ग्रन्थिरूपः अध्यासः। अध्यासः अन्योन्याध्यासरूपो भवति इत्येतदुपपादितं पूर्वम्। आत्मनः अनात्मसु अध्यासो भवति, अनात्मनाम् आत्मनि अपि अध्यासो भवति इत्यतः अयम् अध्यासः अन्योन्याध्यासः इत्येतद् अस्माभिः पूर्वं दृष्टम्। अयम् अन्योन्याध्यासः चिदचिद्ग्रन्थिरूपो भवति। चिदचिद्ग्रन्थिः नाम चैतन्यस्य आत्मनः अचिद्रूपाणाम् अनात्मनाञ्च ग्रन्थिरूपः भवति अध्यासः। नाम आत्मानात्मनां परस्परं सम्बन्धः संजायते, तादात्म्यं संजायते। चिदचिद्ग्रन्थिरूपः चिदचितोः परस्परावच्छेदेन परस्परसम्बन्धरूपः। अध्यासः परस्परसम्बन्धरूपो भवति। चैतन्यं जडञ्च मिलितौ भवतः तादात्म्यापन्नौ भवतः। तत् कथं भवति इति चेत् अन्योन्याध्यासादेव भवति। आत्मनः अनात्मनि अध्यासः, अनात्मनाम् आत्मनि अध्यासः इत्यतः उभयोरपि परस्पराध्यासो वर्तते इत्यतः तत्र चैतन्यस्य जडस्य च तादात्म्यं भवति, तादात्म्यं दृश्यते, तादात्म्यम् अनुभूयते। अत्र कस्यचित् चोद्यस्य अवसरो भवति। अन्योन्याध्यासः आत्मानात्मनोः इतरेतराध्यासः अथवा अन्योन्याध्यासः एव कुतः अङ्गीकार्यः? एकतराध्यासेनैव अस्माकम् अनुभवः सिद्ध्यति। तर्हि अन्योन्याध्यासः कुतः स्वीकार्यः इति काचन शङ्का उदीयात्। ननु एकतराध्यासेनैव द्विविधप्रत्ययोपपत्तेः अलं परस्पराध्यासेन इति एवं शङ्का व्याख्यातृभिरुपस्थापिता। अहं मनुष्यः, अहं मनुष्यः, मनुष्योऽहम् इत्येवं उभयविधः प्रत्ययः अस्माकं दृश्यते। द्विविधः प्रत्ययः दृश्यते। अहं मनुष्यः
इति एकः प्रत्ययः, मनुष्यः अहम् इति अन्यः प्रत्ययः। उभयोरपि प्रत्यययोः तत्र घटः सन्, अत्र दृष्टान्ते किमभिहितम् इति चेत् घटः सन् सन्घटः इत्यादि प्रतीतेः इति भावः। यथा घटः सन्, घटः सन्नाम घटः अस्ति, यदा घटः अस्ति इत्युच्यते तदा घटे अस्तित्वम् आरोप्यते, घटे अस्तित्वम् अध्यस्तम्। सन् घटः, कदाचित् घटः सन् इति वदामः, घटः अस्ति इति, कदाचिदेवमपि वदामः सन् घटः, यदस्ति सः घटः इति। नाम तत्र सत्तायां घटः आरोपितो वर्तते, सति घटः आरोपितो दृश्यते, अपि च घटे सत्ता आरोपिता दृश्यते इति घटसत्तयोर्मध्ये घटं च सत् च घटः च सत् च एतयोर्मध्ये इतरेतराध्यासो दृश्यते। तत्र घटे अस्तित्वम् आरोप्यते, सत्तायां घटत्वं नाम घटरूपं घटस्य नामरूपे अध्यस्ते भवतः। तथैव अहं सन्, अहं चैतन्यम् इत्यत्रापि उभयविधः प्रत्ययो भवति। अहं मनुष्यः इति प्रत्ययं स्वीकुर्मः, अहं मनुष्यः इत्यत्र तत्र मनुष्यः इति शरीरस्य धर्मः, मनुष्यत्वविशिष्टम् इदं शरीरम्। अस्मिन् मनुष्यत्वविशिष्टे शरीरे अहम् इति अहङ्कारविशिष्टस्य चैतन्यस्य अध्यासो भवति। अपि च मनुष्यत्वविशिष्टस्य शरीरस्य अहमि अहङ्कारे अध्यासो भवति इति उभयविधः प्रत्ययो दृश्यते। अहं मनुष्यः, यदा अहं मनुष्यः इति वदामः तदा अहमि नाम अहङ्कारे चैतन्यविशिष्टे अहङ्कारे मनुष्यत्वम् आरोपितं भवति। अपि च यदा मनुष्यः अहम् इति वदामः तस्य विपरीतं मनुष्यः अहम् इति वदामः तदा किं भवति? मनुष्ये अहङ्कारस्य आरोपो भवति। अहङ्कारः नाम चैतन्यविशिष्टः अहङ्कारः, तस्य मनुष्यत्वविशिष्टे शरीरे अध्यासो भवति। एवं द्विविधप्रत्ययस्य निर्वाहार्थम् अस्माभिः द्विविधः अध्यासः अङ्गीक्रियते इति सिद्धान्तः। तदा पूर्वपक्षी पृच्छति, ननु एकतराध्यासेनैव द्विविधप्रत्ययोपपत्तेः अयं द्विविधोऽपि प्रत्ययः अहं मनुष्यः मनुष्योऽहम् इति उभयविधोऽपि प्रत्ययः एकतराध्यासेन एव उपपादयितुं शक्यते। एकतराध्यासो नाम आत्मनि अनात्मनः अध्यासः।
एतावदेव पर्याप्तं भवति। अनात्मनि आत्मनः अध्यासः न अङ्गीकार्यः इति पूर्वपक्षिणः आशयः। अलं परस्पराध्यासेन इत्यतः परस्पराध्यासः न अपेक्षितः इति पूर्वपक्षः। तस्य समाधानमुच्यते। एकतराध्यासे कीदृशी अनुपपत्तिः इत्येतत् प्रदर्श्यते। एकतरस्य अध्यासाङ्गीकारे अन्यतरस्य अभानप्रसङ्गात्। एकतरस्य एव अध्यासे अङ्गीकृते सति अन्यतरस्य भानं न सम्भवति। अत्र किञ्चित् अवगन्तव्यं भवति। दृष्टान्तेन विवृणोमि। यथा शुक्तौ रजताध्यासो भवति, तदा कीदृशी प्रतीतिः? अध्यासस्य रूपं किम्? इदं रजतम् इति। इदं रजतम् इति प्रतीतिः। नाम अध्यासात्मके एकस्मिन् ज्ञाने इदं रजतम् इति इदन्त्वम् अपि भासते, रजतत्वम् अपि भासते। तत्र इदन्त्वस्यापि भानं वर्तते, रजतत्वस्यापि भानं वर्तते। इदं रजतम् इत्यध्यासे इदन्तायाः रजतत्वस्य च भानं भवति इत्येतदस्माकम् अनुभवः। तत्र अध्यासविषये कश्चिन् नियमो वर्तते। अयं नियमः संक्षेपशारीरककर्तृभिरभिहितम्। अध्यस्तमेव परिस्फुरति भ्रमेषु इति। भ्रमेषु यद् अध्यस्तं भवति तदेव अध्यासज्ञाने भासते इति। यद् अध्यस्तं नास्ति तद् अध्यासज्ञाने न भासेत। नाम अध्यासज्ञाने यद्यद् भासते तत् अध्यस्तमेव स्यादिति। तस्मात् यदि इदं रजतम् इति ज्ञाने इदन्त्वं भासते तर्हि तद् इदन्त्वम् अध्यस्तम् इति वक्तव्यं भवति। यदि अध्यस्तं न भवति तर्हि अध्यासज्ञाने तस्य भानमेव न स्यात्। तदेवात्र उच्यते एकतराध्यासाङ्गीकारे यदि केवलस्य अनात्मनः आत्मनि अध्यासः अङ्गीक्रियते तर्हि आत्मा अध्यासे न भासेत, किन्तु आत्मा अपि अध्यासे भासते।
यदा वहम् अयम् अहं मनुष्यः इति वदामः तदा अहङ्कारविशिष्टः आत्मा तस्मिन् अध्यासे भासते। इत्यतः अन्योन्याध्यासः एव अङ्गीकार्यो भवति, न तु एकतराध्यासः। एकतरस्य अध्यासाङ्गीकारे अन्यतरस्य अभानप्रसङ्गात्। यदि एकतरस्यैव अध्यासः अङ्गीक्रियते तर्हि अन्यतरस्य अध्यासे भानं न स्यात्, किन्तु अनुभवानुरोधेन अन्यतरस्य एव अध्यासे भानं दृश्यते न अन्यतरस्य उभयोरपि अध्यासे भानं दृश्यते इत्यतः उभयोः आत्मानात्मनोः परस्पराध्यासः एव सिद्धान्तिना अङ्गीक्रियते। अध्यस्तस्यैव भ्रमे भाननियमात्। तत्र को हेतुरिति चेत् अयं नियमः एव तत्र हेतुः। अध्यस्तस्यैव भ्रमे भाननियमात्। भ्रमे अध्यस्तम् एव भाति, न तु अनध्यस्तम्। तस्मादेव इदं रजतम् इत्यत्र इतरेतराध्यासः स्वीक्रियते। तत्र रजते तत्र शुक्तौ रजतस्य अध्यासो भवति। अपि च रजतस्य इदन्तायाः रजतस्य यः इदमंशो वर्तते तस्य न रजतस्य शुक्तेः यः इदमंशो वर्तते तस्य रजते अध्यासो भवति। प्रथमतः शुक्तौ रजतस्य अध्यासः, ततः परं शुक्तेः इदमंशस्य रजते अध्यासः इति अन्योन्याध्यासः शुक्तिरजतस्थले अपि अस्माभिरङ्गीक्रियते। तथैव अत्रापि आत्मानात्मनोः इतरेतराध्यासः एव सिद्धान्तिभिराद्रियते। इमे रङ्गरजते इति समूहालम्बनवत् अवश्यम् इतरेतराध्यासः। इदानीम् ईदृशः इतरेतराध्यासः कुत्र विस्पष्टं दृश्यते इति चेत् समूहालम्बनभ्रमः इति किञ्चिदस्ति। समूहालम्बनभ्रमः इति समूहालम्बनज्ञानम् इति किञ्चिदस्ति। प्रथमतः समूहालम्बनज्ञानं किमिति अवगन्तव्यम्। यदा एकस्मिन् ज्ञाने द्वे वस्तूनि भासेते, नाम ज्ञानम् एकमेव, तस्मिन् एकस्मिन्नेव ज्ञाने वस्तुद्वयं भासते। नाम द्वयोः वस्तुनोः समूहः एकस्मिन् ज्ञाने भासते। तादृशं ज्ञानं समूहालम्बनज्ञानम् इत्युच्यते।
तस्य ज्ञानस्य आलम्बनम्, आलम्बनं नाम विषयः, समूहः भवति। समूहः नाम द्वयोर्वस्तुनोः अनेकेषां वस्तूनां समुदायः, समूहः तस्य ज्ञानस्य विषयो भवति। तादृशं ज्ञानं समूहालम्बनम् इत्युच्यते। तस्य दृष्टान्तः इमे रङ्गरजते इति, इमे रजतरङ्गे इति। तत्र रजतं नाम किमिति सर्वेपि जानन्ति। रजतं नाम रूप्यम् इत्यर्थः। रूप्यं तु सर्वे जानन्त्येव खलु। रजतं, रूप्यं नाम रजतं, रजतं नाम रूप्यं, कश्चन धातुविशेषः। रजतं कश्चन धातुविशेषः यत् प्रसिद्धं। रङ्गः, रङ्गः इति अन्यः कश्चन धातुविशेषः। यद् रजतसदृशं भवति, रजतसदृशः अन्यः धातुविशेषः रङ्गशब्देनाभिधीयते। यथा इदानीम् एल्यूमिनियम् इति कश्चन धातुर्वर्तते। तादृशः कश्चन धातुः, रजतसमानवर्णः किन्तु रजतात् भिन्नः कश्चन धातुः रङ्गः इत्युच्यते। एवं उभयोः रङ्गरजतयोः क्वचित् समावेशः भवति। तत्र रजतस्य किञ्चित् पात्रं वर्तते, रजतनिर्मितं पात्रं वर्तते, अपरं रङ्गनिर्मितं पात्रं वर्तते तस्य समीपे एव, एकस्मिन्नेव स्थाने। तदा यः रजतं रङ्गं च सम्यक् अवगच्छति तस्य समूहालम्बनज्ञानमुदेति। सः किं वदति? इमे रजतरङ्गे इति। किन्तु अन्यः कश्चन उभयोः सादृश्यं दृष्ट्वा तत्र सः अपि उभयोः अस्तित्वं जानाति तत्र, किन्तु तस्य बुद्धिर्विपरीता भवति। नाम रङ्गे रजतबुद्धिर्भवति, रजते रङ्गबुद्धिर्भवति। सः रजतं रङ्गत्वेन जानाति, रङ्गं रजतत्वेन जानाति। किन्तु एकस्मिन्नेव ज्ञाने उभयोः ज्ञानं भवति। नाम एकस्मिन्नेव ज्ञाने सः रङ्गरजते विपरीतत्वेन पश्यति। तत्र ज्ञानम् एकमेव, किन्तु तस्मिन् ज्ञाने रङ्गे तस्य रजतबुद्धिर्भवति, रजते तस्य रङ्गबुद्धिर्भवति। एवं एकस्मिन्नेव ज्ञाने परस्परं वैपरीत्येन रङ्गरजते अवगच्छति।
अत्र ज्ञानम् एकमेव, किन्तु तस्मिन् ज्ञाने रङ्गरजतयोर्मध्ये तेन अन्योन्यम् अध्यस्तम्। नाम तत्र रङ्गे रजतस्य अध्यासः, रजते रङ्गस्य अध्यासः। एवम् एकस्मिन्नेव ज्ञाने उभयाध्यासः तेन सम्पादितः। एकस्मिन्नेव ज्ञाने परस्पराध्यासः सम्पादितः। तदानीमेव तस्य समूहालम्बनभ्रमः भवति। ईदृशं ज्ञानं समूहालम्बनभ्रमः इत्युच्यते। ईदृशेषु ज्ञानेषु अन्योन्याध्यासः स्पष्टं भवति। तत्र स्पष्टतया अन्योन्याध्यासः अस्ति इत्येतद् अस्माभिरवगम्यते। नाम तस्मिन्नेव ज्ञाने रजते रङ्गबुद्धिः कृता, रङ्गे रजतबुद्धिः कृता। नाम रजते रङ्गस्य अध्यासः, रङ्गे रजतस्य अध्यासः, उभावपि एकस्मिन्नेव ज्ञाने भवतः इत्येतत् स्पष्टम्। इममेव भ्रमं दृष्टान्तं कृत्वा सिद्धान्ती वदति, एवम् अन्यत्रापि इतरेतराध्यासः एव भवति इति। अत्र किञ्चित् अनुमानं कल्पयितुं शक्यते। आत्मानात्मनोः अध्यासः इतरेतराध्यासः अध्यासत्वात्। तत्र दृष्टान्तः समूहालम्बनभ्रमवत् इति। समूहालम्बनवत् इमे रङ्गरजते इति समूहालम्बनवत् अवश्यम् इतरेतराध्यासः। यथा समूहालम्बनभ्रमे इतरेतराध्यासो दृश्यते, तथैव अत्रापि इतरेतराध्यासः भवितुमर्हति इति। इतरेतराध्यासः सिद्धो भवति। ओम पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शान्तिः शान्तिः शान्तिः। हरिः ओम श्री गुरुभ्यो नमः। हरिः ओम।